ॐ श्री गणेशाय नमः। श्री शनैश्चराय नमः। श्री शनिवज्रपञ्जरकवचं विनियोगः। ॐ अस्य श्री शनैश्चरवज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्री कश्यप ऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्री शनैश्चर देवतायै नमः हृदि। श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगाय नमः सर्वांगे। ध्यानम्। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं रसयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्री कश्यप ऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्री शनैश्चर देवतायै नमः हृदि। श्री शनैश्चर प्रीत्यर्थे पाठे विनियोगाय नमः सर्वांगे। ध्यानम्। नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं रसयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वं रसयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वं रसयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वं रसयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वं रसयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं रसयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वं रसयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वं रसयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो। ऋष्यादिन्यासः। श्रीकश्यपऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीशनैश्चरदेवतायै नमः हृदि। श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगाय नमः सर्वाङ्गे। ध्यानम्। नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्रासकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच। शृणुध्वं रसयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनैश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्थितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभो।